ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अत्सन्धिप्रकरणे भवामः। अत्सन्धिप्रकरणस्य अस्माकं क्रमे 250 पाठः गतपाठः प्रवृत्तः। अत्सन्धिप्रकरणे अपि प्रकृतिभावः अत्र प्रचलति। तस्मिन् 250 पाठे अस्माभिः इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रस्थः विचारः कृतः। तत्र विशेषेण इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्मिन् सूत्रे च इति ग्रहणं कर्तव्यं प्रकृत्या इति पदस्य अनुवर्तनार्थम् इति सूत्रकारस्य अभिप्रायः। अतः एव च सः सूत्रे च इति पदं पठति। नैव च इत्यस्य पदस्य पठनस्य अपेक्षा एव सूत्रे नास्ति। प्रकृतिभावस्तु ह्रस्वविधिसामर्थ्यादपि अथवा ह्रस्वविधेः आरम्भसामर्थ्यादपि सिद्धः भवति इति तत्र कथयति भाष्यकारः। एवञ्च भाष्यकारस्य मतं पुरस्कृत्य अस्माभिः विचारविमर्शः तत्र कृतः। किञ्च चक्रेत्र इत्यत्र स्कोः संयोगाद्योरन्ते च इति सूत्रस्य प्रवृत्तिः, सूत्रस्य प्राप्तिः, स्थानिवद्भावेन च तस्य निवृत्तिः, पुनः पूर्वत्र सिद्धे स्थानिवन्न भवति इति पठिष्यमाणवचनस्य परिचयः, तस्य वचनस्यापि तस्य दोषः संयोगादिरोपलत्वणत्वेषु इति वचनेन निरासः अपि अस्माभिः तत्र पठितः। निरासः नाम निवृत्तिः, निवर्तनं। समीचीनं। ततः वार्तिकं पठितं न समासे इति। वाप्यश्वः इत्यादिषु ह्रस्वसमुच्चितः प्रकृतिभावः अर्थात् इको सवर्णे इत्यादिसूत्रस्य प्रवृत्तिः न भवति, असमासे एव भवति इति। ततश्च तत्र वार्तिकान्तरं सितिच इति। सितिच इति वार्तिकम् अस्माभिः आरब्धम् आसीत्। सितिच इत्यस्य वार्तिकस्य अर्थः दृष्टः। यस्मिन् उदाहरणे अस्य अपेक्षा तत् उदाहरणम् अपि अस्माभिः साधितम् आसीत्। पर्शुशब्दात् पर्श्वाणस्वक्तव्यः इत्यनेन तत्र वार्तिकेन णस् इति प्रत्ययः भवति। स च सित् णिदपि अस्ति, णित्वात् तद्धितेष्वचामादेः इत्यस्य सूत्रस्य प्रवृत्त्या आदिवृद्धौ पार्षु अ इत्यवस्थायां यणि पार्श्व उ-स्थाने व इति पार्श्व अपार्श्व सु अं पूर्वरूपादिकं कृत्वा पार्श्वम् इति रूपं भवति इति एतावत् अस्माभिः गतपाठे पठितम् आसीत्, श्रुतम् आसीत्। तदधुना अत्सन्धिप्रकरणस्य 53 पाठः आरब्धः भवति। जानीमः एव च वयं यत् अत्सन्धिप्रकरणस्य समाप्तिं यावत् इदानीम् अस्माभिः तत्र प्रकृतिभावः एव पठनीयः वर्तते। नाम प्रकृतिभावव्यवस्थया अत्सन्धिप्रकरणस्य समापनं भविष्यति। समीचीनम्। अग्रे वयं सरामः। अधुना
गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः एवमासीत्। पर्श्वाणस्वक्तव्यः इति णस् आदिवृद्धिः यणादेशः इत्येवम्। इतः अग्रे अधुना द्रष्टव्यम् अस्ति। किं कथयति व्याख्याता इति चेत् अत्र, अत्र नाम कुत्र? पार्षु अस् अथवा पार्षु असः, अस् अर्थात् णस्, णसः अपि अ अवशिष्यते, यतः अनुबन्धद्वयं तत्र वर्तते। पार्षु अ इत्यवस्थायां तदेव कथयति। अत्र पार्षु अ इति स्थिते उक्तः शाकलो विधिर्न भवति। शाकलविधिः कः? तदेव इको सवर्णे शाकल्यस्य ह्रस्वश्च। तस्य प्राप्तिः कथम् इति चेत् पार्षु इति एकं पदं वर्तते। तस्मात् पदात् सित् इति प्रत्ययः कृतः वर्तते, स च अजादिः वर्तते। इदानीं भवन्तः चिन्तयेयुः, भोः पार्षु इत्यस्य न तु सुबन्तत्वम् अस्ति, न च तिङन्तत्वम् अस्ति, कथं तस्य पदत्वम् उच्यते? कथञ्च पदत्वं प्रतिपाद्य ततः परं तस्य तत्र इकोसवर्णे शाकल्यस्य ह्रस्वश्च इत्यनेन पर्जन्यवल्लक्षणप्रवृत्त्या प्रकृतिभावः ह्रस्वविधानं च उच्यते। प्रकृतिभावस्तु प्राप्नोति, परन्तु ह्रस्वः पर्जन्यवल्लक्षणे लक्षणप्रवृत्त्या प्रवर्तते। यतः पार्षु इत्यत्र उ इति आदौ एव मूलावस्थातः एव ह्रस्व उकारान्तः शब्दः वर्तते। अतः पदत्वं कथं? यतः इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्य सूत्रस्य प्रवृत्त्यर्थं पदस्य अन्ते अपेक्षितः उकारः। समीचीनम् इति चेत् तत्र उच्यते। पदविधायकानि तत्र 4 सूत्राणि वर्तन्ते। सुप्तिङन्तं पदं नः केसिति च स्वादिष्व सर्वनामस्थाने इति। सिति च इति अस्माभिः वार्तिकं पठ्यमानं वर्तते इति अवधानं कुर्वन्तु। अस्य भिन्नः अर्थः कस्य? वार्तिकस्य। अनेन तु शाकलविधेः निषेधः क्रियते सितिपरतः। अष्टाध्याय्यां तत्र 4थे पादे प्रथमाध्यायस्य यत् सिति च इति सूत्रं तस्य तु भिन्नः अर्थः, अर्थात् सिति च इति वार्तिकम् अपि अस्ति यदस्माभिः अधुना पठ्यमानं वर्तते। तत्र अष्टाध्याय्यां सिति च इति सूत्रं तस्य भिन्नः अर्थः, तत्सूत्रमपि। तस्य कः अर्थः? सितिपरतः पूर्वं विद्यमानस्य अङ्गस्य पदसंज्ञा भवति। यथा अत्र पर्षुशब्दात् कः प्रत्ययः कृतः? णस्। स च कीदृशः? सित्। अथ तादृशे सिति परतः पर्षु इत्यस्य पदसंज्ञा भवति। एवं खलु? न च अत्र भसंज्ञया तत्र पदसंज्ञायाः बाधः भवति। कुतः? यतः सिति च इति भसंज्ञायाः अपि अपवादः भवति इति अग्रे पठिष्यते। अन्यविधः या पदसंज्ञा अस्ति तस्याः बाधः तत्र यचिभम् इत्यनेन क्रियते, परन्तु सिति च इति पदसंज्ञायाः बाधः यचिभम् इत्यनेन न क्रियते। तद् अग्रे स्पष्टीभविष्यति। सद्यः सिति च इत्यनेन पर्षु इत्यस्य पदसंज्ञा अस्ति इति अस्माभिः तत्र बुद्धौ स्थापनीयम्। एवञ्च तत्र इदानीं तत्र णस् प्रत्यये सति आदिवृद्ध्यादिकं कृत्वा पार्षु इति यल्लब्धं वर्तते, पार्षु अ इति यल्लब्धं वर्तते, तत्र पार्षु इत्यस्य पदत्वम् अस्ति।
अनेन ज्ञातम् अस्माभिः यत् सुबन्तमेव पदं न भवति अथवा तिङन्तमेव पदं न भवति। तत्र इतोपि सूत्रत्रयं वर्तते, अग्रे अग्रे तत् सूत्रत्रयं पठिष्यते। एकत्रैव अष्टाध्याय्यां सन्ति। सुप्तिङन्तं पदं नः केसिति च स्वादिश्व सर्वनामस्थाने इति 4 सूत्राणि। अतः अधुना अत्र पार्षु इत्यस्य पदत्वात् अस्य पदस्य अन्ते इक् लभ्यते। स च कः? उ इति वर्णः इक् इति प्रत्याहारे अन्तर्भवति वा न वा इति चेत् भवति। अतः इक् लब्धः पदान्ते यदि, तर्हि इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्य प्राप्तिः अपि जायते। पदान्ते इक् अस्ति, ततः परतः अणसः अ इति अवशिष्टः वर्तते। अवशिष्टः यः वर्तते सः अस्य पदान्ते विद्यमानस्य उ इत्यस्य असवर्णः अपि अस्ति। यद्यद् लब्धव्यम् इको सवर्ण इत्यादिना सूत्रेण तत्तत् सर्वम् अत्र अस्ति। अतः तत्सूत्रं पार्षु अ इत्यवस्थायां प्रकृतिभावं कर्तुं ह्रस्वस्य उकारस्य च उ इति ह्रस्वम् एव कर्तुम् उद्युक्तं वर्तते। परन्तु सा तस्य उद्युक्तता वारणीया अस्ति। वार्यते च सिति च इति वार्तिकेन। वार्तिकेन सिति च इत्यनेन उच्यते भोः सिति परतः अपि शाकलह्रस्वविधिः न प्रवर्तताम्। अतः प्रकृते तत्र पर्षु इत्यत्र शाकलविधिः न प्रवर्तते। तस्मात् नित्यः एव यण अत्र भवति। पार्षु ऊस्थाने व पार्श्व अ पार्श्व सु अं पूर्वरूपं पार्श्वम् इति भवति। यदि तु सिति च इति वार्तिकं न स्यात् तर्हि तु प्रकृतिभावयुक्तमपि रूपं पार्षु अ अथवा पार्षु अम् इति अलप्स्यत। तच्च रूपं नापेक्षितम्। अतः इदं वार्तिकं तत्र स्वकीयं प्रयोजनम् अर्हति। समीचीनं। तदेव अयमेव आशयः व्याख्यातुः अस्याः पङ्क्तेः। किम् उक्तवान्? अत्र पार्षु अ इति स्थिते उक्तः शाकलो विधिर्न भवति इत्युक्तवान्। समीचीनम्। अग्रे कथयति। मूले एतावदेव, मूलस्य एतावानेव अभिप्रायः। अग्रे मूलसम्बद्धाः केचन विचाराः इतोपि उच्यमानाः वर्तन्ते। कथयति। ओर्गुणः तु न भवति, ओर्गुणः तु न नाम पार्षु अ इत्यवस्थायां पार्षु अ इत्यत्र यः उकारः वर्तते तस्य उकारस्य ओर्गुणः इत्यनेन सूत्रेण ओ इति तु न भवति। यदि भविष्यति तर्हि किं भविष्यति? पार्षो अ तदनन्तरम् एचो यवायावः इत्यनेन अवादेशे सति पार्श् अव् अ पार्शव सु अं पूर्वरूपं पार्शवम् इति अनिष्टं रूपं भविष्यति। परन्तु प्रयोगः कः अपेक्षितः? पार्श्वं, यच्च अस्माभिः साधित एव। परन्तु प्राप्तिः अस्ति खलु कस्य? ओर्गुणः इत्यस्य। तत्र उच्यते न ओर्गुणः तु न, नाम तस्य प्राप्तिः भासते परन्तु नास्ति। कुतः नास्ति? कारणं कथयति। भस्यैव तद्विधानात् इति। ओर्गुणः कीदृशस्य उकारस्य ओ इति गुणं करोति इति चेत् भसौन्यकस्य एव इति। प्रकृते च
पार्षु अ इत्यवस्थायां पार्षु इत्यस्य भसंज्ञा नास्ति। कुतः? तत्र कारणं कथयति। सिति च इति पदत्वेन भत्वबाधात् इति। नाम अष्टाध्यायीस्थं यत् सूत्रं वर्तते सिति च, तेन सित् णस् यः वर्तते तादृशप्रत्यये परतः यस्मात् सः प्रत्ययः विहितः तस्य पदसंज्ञा उच्यते। अतः विशेषविधानसामर्थ्यात् अस्य भत्वम् अपि न भवति। यद्यपि पदसंज्ञायाः बाधिका भसंज्ञा भवति, परन्तु सिति च इति सूत्रविषये न। सिति च इति सूत्रविषये तु वैपरीत्यम् अस्ति। सिति च इत्यनेन भत्वस्यापि बाधः क्रियते। कथं क्रियते? अग्रे अग्रे इतोपि स्फुटतया ज्ञास्यते। आहत्य भसंज्ञा एव पार्षु इत्यस्य नास्ति इति कृत्वा तत्र पदसंज्ञायाः बाधः अपि न भवति। नाम पदसंज्ञा भसंज्ञायाः बाधिका अस्ति सिति च इति सूत्रविषये, न तु भसंज्ञा पदसंज्ञायाः बाधिका अस्ति इति स्मर्तव्यं। समीचीनम्। अतः प्रकृते भसंज्ञाभावात्, नाम पार्श्व इत्यस्य भसंज्ञा नास्ति इति कारणात् ओरुगुणः इत्यपि न प्रवर्तते। यतः भस्य इत्यस्मिन् अधिकारे ओरुगुणः इति पठ्यते। अतः समीचीनम्। तर्हि इति एका शङ्का उपस्थिता, तस्याः परिहारः कृतः। यद्यपि भवद्भिस्तु अस्याः पङ्क्तेः अवगमनाय यदि अधुनैव यत्नः क्रियते तर्हि गत्वा एकवारं यचिभम् इति सूत्रं पश्यन्तु, सिति च इत्यस्य सूत्रार्थं पश्यन्तु, ओर्गुणः इत्यस्य सूत्रार्थं पश्यन्तु। एतत् सर्वस्यापि सूत्रार्थं दृष्ट्वा पुनः एतां पङ्क्तिं पठन्ति चेत् अवगमनं भविष्यति। नास्ति चेत् तर्हि अनुपदमेव यदा एतेषां प्रसङ्गाः उपस्थिताः भविष्यन्ति, ओर्गुणः सिति च यचिभम् इत्यादीनां, तर्हि तत्र तु स्पष्टता भविष्यत्येव। परन्तु अधुनारभ्य एव अतिरिक्तं प्रयत्नं यदि करिष्यन्ति तर्हि तावता प्राप्तिसमयं यावत्तु भवतां सः विषयः अतीव दृढः बुद्धौ स्थास्यति भवतु नाम इति एकं विचारान्तरम् उपस्थापितवान् व्याख्याता। अधुना विचारान्तरं किञ्चन स्थापयन्नस्ति। कथयति अचुञ्यणिति इति वृद्धिरपि न भवति। एवं खलु अजन्तस्य अङ्गस्य वृद्धिः स्यात् ङिति णिति च प्रत्यये परतः इत्युच्यते। केन? अचुञ्यणिति इत्यनेन। अत्र तादृशी स्थितिः अस्ति। पर्षु अणस् इत्यवस्थायां पर्षु इति यद् अङ्गं वर्तते, अङ्गं किं भवति? यस्मात् प्रत्ययः विधीयते तद् अङ्गं भवति। तदर्थं शब्दाधिकारे वयं सूत्रमपि पठिष्यामः, यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इति। तर्हि पर्षु इत्यत्र यदङ्गं वर्तते तस्य अन्ते अच् अस्ति, अजन्तम् अङ्गं तद् वर्तते। परतः अणित् प्रत्ययः अपि अस्ति। सम्यक्। अतः अत्र तस्य वृद्धिः स्यात्। केन? अचुञ्यणिति इति शङ्क्यते। परन्तु तस्य वृद्धिः स्यात् तर्हि अनिष्टं रूपं स्यात्। ऊ स्थाने औ इति रूपं स्यात्, इति वृद्धिवर्णः स्यात्। पर्षौ अ इत्यवस्थायाम् औ इत्यस्य आवादेशः स्यात्। पर्षाव् पर्षाव सु सत् अम् इत्यादिकं कृत्वा पर्षावम् इति अनिष्टं रूपं स्यात्। तन्मा भूत्। एतदर्थमग्रे युक्तिः प्रदर्श्यते, परन्तु या अत्र वृद्धिः नाम अचुञ्यणिति इत्यनेन अजन्तस्य अङ्गस्य अन्त्यस्य
उ इत्यस्य वृद्धिः या आशङ्किता वर्तते पूर्वपक्षिणा, तस्याः निवृत्तिः अग्रे उच्यते। नाम कुतः न भवति एषा वृद्धिः, एषा अन्त्यवृद्धिः इत्यपि उच्यते। अतः कुतः, यतः अन्त्यस्य स्वरस्य स्थाने एषा वृद्धिः जायमाना वर्तते। पर्षु इत्यत्र अन्त्यः स्वरः कः, उ, अतः एषा अन्त्यवृद्धिः इत्यपि उच्यते। या तु अस्माभिः पार्श्वम् इति रूपसिद्धिवेलायां पकारोत्तरवर्ती अकारस्य स्थाने आ इति वृद्धिः कृता, सा वृद्धिः आदिवृद्धिः उच्यते। सा च वृद्धिः केन भवति, तद्धितेष्वचामादेः इत्यनेन भवति। तर्हि तत्र आदिवृद्धिः का अन्त्यवृद्धिः का इति स्पष्टीकरणम् अस्माभिः अधुनैव कृतम्। अचुण्यणिति इति अन्त्यवृद्धिः, तद्धितेष्वचामादेः इति आदिवृद्धिः। कुतः, यतः तद्धितेष्वचामादेः इत्यनेन आद्यस्य अचः वृद्धिः क्रियते, अतः सा आदिवृद्धिः। अचोण्यणिति इति वृद्ध्या अन्त्यस्य वृद्धिः क्रियते, अतः अचोण्यणिति इति अन्त्यवृद्धिः अथवा अन्त्यवृद्धिविधायकं सूत्रम्। समीचीनम्। तर्हि एषा वृद्धिरपि, नाम अचोण्यणिति इत्यनेन वृद्धिरपि न भवति। कुतः, कथयति। आदिवृद्ध्या तद्बाधात् इति। नाम आदिवृद्ध्या अन्त्यवृद्धेः बाधः क्रियते इति। नाम तद्धितेष्वचामादेः यदा एकस्मिन्नेव पदे क्वचित् आदिवृद्धिरपि प्राप्ता भवति, अन्त्यवृद्धिरपि प्राप्ता भवति, तत्र आदिवृद्धिः या भवति सा अन्त्यवृद्धिं प्रबाध्य प्रवर्तते इत्यर्थः। एवं खलु, नाम अन्त्यवृद्धेः बाधं करोति। तथा च मूलकारो वक्ष्यति, नाम आदिवृद्धिः अन्त्यवृद्धेः बाधिका भवति स्वप्राप्तिभेदस्थले सत्यपि। अर्थात् आदिवृद्धेः स्थानं भिन्नम्, अन्त्यवृद्धेः चापि स्थानं भिन्नं, तथापि बाध्यबाधकभावः अनयोः अस्ति। कथम् अस्ति तत्तु अग्रे वक्ष्यते, तत्सर्वम् अधुना न उच्यते। तद्धितप्रकरणेषु वक्ष्यते। अपत्याधिकारप्रकरणे तत्रापि तस्यापत्यमिति सूत्रव्याख्यानसन्दर्भे वक्ष्यते। तदेव अत्र व्याख्याता कथयन्नस्ति। तथा च मूलकारो वक्ष्यति, नाम मूलकारः तत्र कथयिष्यति किम्। आदिवृद्धिः अन्त्योपदः वृद्धिः बाधते इति। नाम आदिवृद्धिः या भवति सा आदिवृद्धिः अन्त्यवृद्धिम् अर्थात् अचोण्यणिति इति यथा वर्तते तथा, अपि च उपदः वृद्धिमपि, उपदः वृद्धिः नाम अतु उपधायाः इत्यनेन विधीयते, तां वृद्धिमपि आदिवृद्धिः प्रबाध्य प्रवर्तते इति मूलकारः तद्धितप्रकरणे स्वयमेव वक्ष्यति। अतः पार्षु अस् इत्यत्र अचोण्यणिति इत्यनेन अन्त्यवृद्धिस्तु न शङ्क्या इत्यपि पठिष्यमाणः कश्चन विचारः ग्रन्थकारेण अस्माकं पुरतः, तस्य विचारस्य बीजं वपता अथवा बीजम् उत्पादयता अस्माकं बुद्धौ कश्चन विचारः अत्र उपस्थापितः। अस्य यावच्छक्यम् अवगमनाय अस्माभिः विधेयस्तत्र प्रयत्नः। अग्रे कथयति। अत्र इदानीं विचारान्तरं, वार्तिकसम्बद्धं विचारान्तरम् उपस्थापयति। अत्र सिन्नित्यसमासयोः शाकलप्रतिषेधः इति वार्तिकं, नाम वार्तिककारेण वस्तुतः इदं वार्तिकम् एवं पठितं, नाम तत्र यदस्माभिः वार्तिकद्वयं पूर्वं पठितं खलु, न समासेस् इति च, तन्मया तत्र उक्तमासीत् यद् इदं एकस्यैव वार्तिकस्य विभज्यपाठः कृतः वर्तते। यद्यपि वार्तिककारेण एकवाक्यत्वेन इदं वार्तिकम् उक्तम् अस्ति, तच्च एवं भवति। कथं
सिन्नित्यसमासयोः शाकलप्रतिषेधः एवम् एवं खलु कथयति इति वार्तिकम् अग्रे कथयति तदिह द्विधा विभज्य व्याख्यातम् नाम ग्रन्थकारेण भट्टोजिदीक्षितेन द्विधा विभज्य व्याख्यातं नाम एकः भागः अस्य कृतः न समासे द्वितीयः कृतः सिति च इत्येवं रूपेण अग्रे कथयति न चैवं सति वाप्यश्वः इत्यत्र कथं शाकलप्रतिषेधः इति नाम तत्र वाप्यश्वः इत्यत्र शाकलप्रतिषेधः उक्तः खलु अस्माभिः केन न समासे इत्यनेन कुतः का शङ्का इति चेत् कथयति अग्रे तत्र समासस्य वैकल्पिकत्वादिति वाच्यं नाम वाप्यश्वः इत्यत्र तु नित्यसमासः नास्ति एवं खलु सः समासस्तु वैकल्पिकः नाम वाप्यश्वः इत्यपि उपयुज्यते वाप्याम् अश्वः इत्यपि प्रयोगो भवति सः नित्यसमासो न नित्यसमासाश्च के अनित्यसमासाश्च के इति तु समासप्रकरणे विस्तरेण स्फुटीभविष्यति एवं खलु तर्हि तत्र उच्यते तर्हि शाकलप्रतिषेधः कथं तत्र वक्तुं शक्यते यतः तत्र तु नित्यसमासः नास्ति खलु यतः वार्तिकं पठन्तु उपरि वार्तिकं किमुक्तं सिन्नित्यसमासयोः शाकलप्रतिषेधः नाम अयं शाकलप्रतिषेधः तत्रैव प्रवर्तताम् यत्र नित्यसमासः भवति वाप्यश्वः इति तु नित्यसमासो न अतः अनित्यसमासत्वात् कथं शाकलप्रतिषेधः तत्र प्रवर्तेत इति शङ्का नाम इति न वक्तव्यं कुतः तत्र अग्रे लिखति भाष्ये नित्यग्रहणस्य प्रत्याख्यातत्वात् इति भाष्ये नित्यग्रहणस्य प्रत्याख्यानं कृतमस्ति भोः क्व नित्यग्रहणं समग्रे वार्तिके एकवाक्यपरके वार्तिके किं तद् अत्रैव लिखितं खलु सिन्नित्यसमासयोः शाकलप्रतिषेधः इति इत्यत्र नित्यग्रहणं भाष्ये प्रत्याख्यातं वर्तते इति तस्य प्रत्याख्यानं कृतं वर्तते इति एवं खलु अतः वस्तुतः एतत् प्रत्याख्यानबुद्धिं पुरस्कृत्य एव तत्र पृथक् पृथक् वार्तिकद्वयं कृतवान् ग्रन्थकारः सः न समासे इति एकं वार्तिकं कृतवान् प्रत्याख्यातं पक्षं सः न स्वीकृतवान् एव यः कोऽपि समासो भवतु तत्र शाकलवृद्धेः प्रतिषेधो वक्तव्यः स नित्यो वा भवतु अनित्यो वा भवतु सः समासः वाप्यश्वः इति अनित्यः एव अस्ति समासः नित्यः यदि स्यात् तर्हि तु वाप्याम् अश्वः इति वाक्यं कदापि न स्यात् वाप्यश्वः इत्येव स्यात् अपि च सिति च इति पृथक्तया वार्तिकम् उक्तवान् इति कश्चन विचारः अत्र उक्तः इति एतावांश्च विशेषः तत्र इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रगतः तत्सूत्रगतवार्तिकद्वयगतश्च भवति एवञ्च तत्र प्रकृतिभावस्य द्वितीयं कुसुमम् अस्माभिः प्रकृतिभावमालायां गुम्फितम् अर्थात् द्वितीयं सूत्रं पठितम् इत्यर्थः इको सवर्णे शाकल्यस्य ह्रस्वश्च इति वार्तिकद्वयञ्च समीचीनम् अधुना गतप्रकरणेषु तत्र
यावदहं स्मरामि प्रायः द्विः उपसर्गादृधातौ इत्यत्र अपि च ऋतिसवर्णे रुवा लुतिसवर्णे लुवा इत्यत्र च स्मृतं ऋत्यकः इति सूत्रम् अधुना पठिष्यते। मन्ये भवद्भिः अत्र आगत्य पादटिप्पणी लिखिता स्यात्। मया तु न लिखिता, परन्तु स्मरणे स्थितं। स्मरणे यदि न तिष्ठति स्म तर्हि भवतां कृते एवं वदामि स्म यद्भोः तत्र प्राक्तनप्रकरणे क्वचित् अस्य चर्चा जाता, अतः तेन प्रकरणेन सह तस्मिन् प्रकरणे अस्य भवन्तः सामञ्जस्यं कुर्वन्तु। एतत् पठित्वा तत्रत्यं विषयं स्पष्टीकृत्य आगच्छन्तु। परन्तु मम स्मरणे स्थितम्, अतः वदन्नस्मि। उपसर्गादृधातौ, तत्र धातौ इति योगविभागद्वारा पाक्षिकोऽपि प्रकृतिभावः अत्र न प्रवर्तेत इति उक्तमासीत् खलु। यदि नास्ति स्मरणे तर्हि गत्वा द्रष्टुं शक्नुवन्ति सकृत्। ततश्च तत्र ऋतिसवर्णे रुवा लुतिसवर्णे लुवा अत्र पाक्षिकः प्रकृतिभावः वक्ष्यते इति तत्र उक्तं ऋत्यकः इत्यनेन। अतः सेयं वेला उपस्थिता वर्तते यत् पूर्वं चर्चितस्य ऋत्यकः इत्यस्य सूत्रस्य प्रकरणानुरोधेन इदानीं वयं पठनं कुर्मः। तत्र अष्टाध्याय्याम् इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रानन्तरं साक्षात् अग्रिमं सूत्रम् इदमेव वर्तते। किं? ऋत्यकः इति। समीचीनम्। सूत्रे द्वे पदे स्तः। ऋति इति ऋशब्दात् तपरकरणं कृतम् अस्ति। ऋत् तपरकरणस्य च प्रयोजनं वयं जानीमः। तपरस्तत्कालस्य इति। अकः इति अपरं पदं वर्तते। प्रथमाविभक्तेः बहुवचनान्तं तत्पदं भवति। अक् अकौ अकः। तत्र एङः पदान्तादति इत्यस्मात् पदान्ताः इति अनुवर्तते, नाम विभक्तिविपरिणामेन पदान्ताः इति लभ्यते। इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यतः ह्रस्वः शाकल्यस्य इत्यनयोः पदयोः अनुवर्तनं भवति। तदिदं सर्वं व्याख्यात्रापि उच्यमानं वर्तते। पश्यन्तु व्याख्यातारं। ऋत्यकः अक इति षष्ठी। षष्ठी इति अस्तु, षष्ठी अपि शक्यते। नाम अक् यः वर्तते तस्य अकः प्रकृतिभावविधानं भवति इति, अथवा ते अकवर्णाः अथवा सः अकवर्णः प्रकृत्या तिष्ठति, अर्थात् प्रकृतिभावपूर्वकं तिष्ठति इति। प्रथमया अपि सङ्गतिः भवितुम् अर्हति, षष्ठ्यन्ततया अपि सङ्गतिः भवितुम् अर्हति, उभयथा अपि सङ्गतिः भवितुम् अर्हति, क्लेशो नास्ति। भवतु। अग्रे कथयति शाकल्यस्य ह्रस्वश्च इत्यनुवर्तते। तदुक्तमेव। असवर्णे इति निवृत्तं, नाम इको सवर्णे इकः असवर्णे शाकल्यस्य ह्रस्वश्च इत्यत्र असवर्णे इति पदं खलु पठितम्। अतः तत्तु निवृत्तं, तस्य तु निवृत्तिः जाता इत्यर्थः। समीचीनम्। एङः पदान्तादति इत्यतः पदान्तात् इत्यनुवर्तते। तच्च षष्ठ्यन्ततया विपरिणम्यते। नाम पदान्तानाम् अकाम् अथवा पदान्तस्य वर्तते, पदान्ते विद्यमानाः सन्ति ये अकः तेषां प्रकृतिभावः भवति। यदि ततः परतः अक् भवति, नाम तेभ्यः पदान्तेभ्यः परतः अक् इति भवति इत्यपि विभक्तिभेदेनापि तत्र अर्थः कर्तव्यः। यतः एतेषां प्रकृतिभावः अपेक्षितः इति एकः अर्थः अस्माकम् अपेक्षितः अस्ति।
एतेभ्यः परे च अकः अपेक्षिताः भवन्ति इति अपरोऽपि अर्थः अपेक्षितः अस्ति। समीचीनं। कथयति अग्रे स्वयं सूत्रार्थं कथयति। व्याख्याता कथयन्नस्ति पश्यन्तु। ततः पदान्तस्य अकः पदस्य अन्ते यः वर्तते अक् सः तस्य ऋति अर्थात् ह्रस्व ऋवर्णः यदा परतः भवति तदा ह्रस्वः वा स्यात्, नाम ह्रस्वादेशः विकल्पेन भवति इति एकं सम्पद्यते। नाम इति एकम् अत्र वाक्यं सम्पद्यते। नाम सूत्रार्थस्य एकं वाक्यं सम्पद्यते। इदानीं तत्र कथ्यते चकारात् प्रकृत्या इत्यनुकृष्यते इति। नाम इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यत्र यः चकारः यः वर्तते तेन प्रकृत्या इति अनुकृष्यते। परन्तु अस्मिन् सूत्रे तु चकारः नास्ति। अतः प्रायः तत्र गतसूत्रे विद्यमानस्य चकारस्य विषये एषः कथयन्नस्ति इति भाति। ऋत्यकः इत्यत्र तु चकारः नास्ति, अन्यथा ऋत्यकश्च इति पठेत्। अतः गतसूत्रेण सह एव सम्बन्धः अत्र ज्ञेयः। तत्र चकारग्रहणेन तत्र यत्पदं प्रकृत्या इति अनुवृत्तं तद् अत्रापि वर्तते इत्यर्थः। समीचीनं। कथयति उक्तः ह्रस्वः प्रकृत्या अवतिष्ठते इति द्वितीयं वाक्यं सम्पद्यते। नाम यथा गतसूत्रे तद्वत्। अतः तत्र एवं रीत्या प्रकृतिभावः भवति। नाम यस्य ह्रस्वः उक्तः सः प्रकृत्या तिष्ठति, नाम तस्य सन्ध्यादिकार्यं न भवति इति द्वितीयं वाक्यम् अत्र सम्पन्नं भवति इति अर्थः। तदाह नाम सूत्रार्थं कथयति। मूले आह किमाह तत् पश्यन्तु। ऋतिपरे अकः प्राग्वत् इति। नाम ऋतिपरतः ये अकः वर्तन्ते ते प्राग्वत् नाम पूर्ववत् प्रकृतिभावं प्राप्नुवन्ति इत्यर्थः। समीचीनम्। अग्रे कथयति ब्रह्मऋषिरिति। नाम उदाहरणं प्रस्तौति। तत्र कथयति ब्रह्मा ऋषिः इति स्थिते का स्थितिः भवति? ब्रह्मा ऋषिः एवं खलु। गतसूत्रे अस्मिन् सूत्रे च कः भेदः अस्ति ज्ञातः खलु। अत्र परतः ऋवर्णः एव अपेक्षितः। अपि च पूर्वतः नाम पूर्वतस्य अन्तिमम् अत्र अन्तिमः वर्णः तत्र अक् वर्णः भवितुमर्हति। गतसूत्रे तु इकः आसन्, इको सवर्णशाकल्यस्य ह्रस्वश्च। अत्र तु अकः अपेक्षिताः सन्ति इत्यपि बुद्धौ स्थापनीयम्। इति भेदः द्वयोः सूत्रयोः वर्तते। गतेन एव सूत्रेण तत्र सिद्धिः भवति तत्र ब्रह्मर्षिः इत्यादीनाम् इति तु न शङ्कनीयम्। समीचीनं। किं कथयति? ब्रह्मा ऋषिः इति स्थिते आकारस्य ह्रस्वः प्रकृतिभावश्च येन ऋत्यकः अनेन आकारस्य ह्रस्वविधानं भवति, तस्य प्रकृतिभावः अपि भवति इत्यर्थः। समीचीनं। तर्हि रूपं किं लभ्यते? ब्रह्मऋषिः इति एकस्मिन् पक्षे रूपं लभ्यते। यतः तत्र
शाकल्यस्य मते एव इदमपि विधानं वर्तते, अतः एव शाकल्यस्य ह्रस्वश्च इति अनुवर्तते। अतः शाकल्यस्य एव इदं मतं भवति इति स्मर्तव्यम्। तर्हि शाकल्यनामग्रहणसामर्थ्यात् विकल्पेन एषा व्यवस्था भवति इत्यपि चिन्तनीयं। समीचीनं। नाम एकस्मिन् पक्षे एव अयं प्रकृतिभावः, अपरत्र तु न भवति। अतः अग्रे कथयति, ततश्च आदुगुण इति रपरः अकारो न भवति। नाम ब्रह्म ऋषिः इत्यत्र नाम प्रकृतिभावे जाते अत्र प्रकृतिभावपक्षे आदुगुणः इत्यनेन अकारः रपरसन् न प्रवर्तते इति अत्र अर्थः ग्राह्यः। अग्रे कथयति, अत्र आकारस्य इक्त्वाभावात् इको सवर्णे इत्यप्राप्ते इदं वचनम् इति। नाम आकारः यः भवति सः आकारः, आकारः कस्य? ब्रह्म इत्यत्र विद्यमानः यः आ इति वर्णः तस्य। इक्त्वाभावात् नाम इक्तुं नाम इकि सः आ नान्तर्भवति इति कारणात् इको सवर्णे इति अप्राप्ते इदं वचनं। नाम इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्य प्राप्तिः अत्र न भवति, अतः कृत्वा इदं वचनम् अत्र उच्यते। किम्? ऋत्यकः इति। ततः कथयति ब्रह्मर्षिरिति इति। नाम पक्षे गुणः अपि भवति। ऋतिपरे अकः प्राग्वत्, यतः इदं विधानमपि शाकल्यस्य मते एव अस्ति इति उक्तमेव खलु। अतः अन्येषाम् आचार्याणां मते तु तत्र ह्रस्वसमुच्चितः प्रकृतिभावः न भवति ऋतिपरतः अकः, परन्तु गुणः एव भवति। अतः यस्मिन् पक्षे गुणः भवति तत्र ब्रह्मर्षिः इति, ब्रह्मा ऋषिः ब्रह्मर्षिः इति रूपं भवति। तदेव अग्रे कथयति, उक्तह्रस्वसमुच्चितप्रकृतिभावाभावपक्षे। नाम ऋत्यकः इत्यनेन सूत्रेण यः प्रकृतिभावः क्रियते विकल्पेन तस्य तस्मिन् पक्षे यस्मिन् पक्षे प्रकृतिभावः न भवति। यतः भवति न भवति इति खलु विकल्पः। कथयति, आदुगुणः इति अकारः ब्रह्मा ऋषिः इति अवस्थायाम् आऋ अनयोः स्थाने अ इति भवति। गुण एकादेशः रपरत्वं नाम सः रपरस्सन् प्रवर्तते। अतः ब्रह्म ऋषिः मेलनेन ब्रह्मर्षिः इति रूपं भवति इत्यर्थः। कथयति, ऋत्यस्य इत्येव तु न सूत्रितं, ऋति अस्य एतावदेव तु सूत्रं न कृतं, परन्तु सूत्रं किं कृतं? ऋति अकः ऋत्यकः इति सूत्रं कृतं। ऋत्यस्य नाम अस्य अकारस्य एवं रीत्या सूत्रार्थः सूत्रं न कृतं। नाम ऋतिपरे अकारस्य प्रकृतिभावः भवति इति तर्हि सूत्रार्थः भवति स्म, एवं खलु। यदि ऋत्यस्य इत्येवमेव सूत्रं क्रियते स्म तर्हि अग्रे कथयति, नाम ऋत्यस्य एतावदेव सूत्रं न कृतं। कुतः? तद् अग्रे कथयति, होतृ ऋकार इत्यत्र प्रकृतिभावार्थम् अग्रहणस्य आवश्यकत्वात् इति। तत्र उक्तमासीत् खलु, ऋतिसवर्णे ऋवा लुतिसवर्णे लुवा इत्यत्र पाक्षिकः प्रकृतिभावः वक्ष्यते इति। तदपि स्मारयन्नस्ति। पुनः ऋत्यकः इति सूत्रं यदुक्तम् अस्मिन् सूत्रे अकः इति ग्रहणं कृतं, न तु ऋत्यस्य इत्युक्तम् इति। तत्र ऋत्यस्य
ऋत्यकः इत्यस्य सूत्रस्य प्रयोजनमपि कथयन्नस्ति। यतः ऋत्यस्य इत्येव यदि उच्येत तर्हि होतृ ऋकारः इत्यत्र ऋवर्णः परतः तु अस्ति, परन्तु पूर्वपदस्य अन्ते अकारः नास्ति। पूर्वपदस्य अन्ते तु कः अस्ति? ऋ इति वर्णः अस्ति। अतः ऋवर्णस्यापि पूर्वपदस्य अन्ते ग्रहणं भवतु। तदर्थं तत्र ऋत्यस्य इति सूत्रं न कृतम्, अपि तु ऋत्यकः इति सूत्रं कृतम्। यतः ऋति अस्य एतावदेव उक्ते सति तु केवलस्य अकारस्य एव ग्रहणं पूर्वपदस्य अन्तवर्णार्थं स्यात्। तत्र ऋवर्णस्य अन्तर्भावः न स्यात्। तेन होतृ ऋकारः इत्यत्र प्रकृतिभावः, पाक्षिकः प्रकृतिभावः न सिद्ध्येत्। अतः होतृ ऋकारः इत्यत्रापि पाक्षिकः प्रकृतिभावः यथा स्यात् तदर्थं ऋत्यकः इति सूत्रं कृतम्। ततः अग्रे उच्यते, नाम ऋत्यकः इति सूत्रं प्रति पदान्ताः इत्यस्य पदस्य अपि अनुवर्तनं भवति। नाम एङः पदान्तादति इत्यस्मात् पदान्तात् इति यदनुवर्तते तद् अत्र पदान्ताः इति रूपेण श्रूयते। अर्थात् आहत्य पदान्ताः इत्यस्य अनुवर्तनं भवत्येव इत्यर्थः। नाम पदान्तग्रहणम् अत्र अपि क्रियते, यथा गतसूत्रे पदान्तग्रहणं कृतं तदेव अग्रे मूले कथयति पश्यन्तु। पदान्ताः इत्येव नाम ऋतिपरे अकः प्रकृत्या भवन्ति, तेषां ह्रस्वविधानञ्च भवति इति तत्र तादृशानाम् एव अकाम् इदं विधानं ये अकः पदस्य अन्ते विद्यमानाः भवन्ति। यतः ब्रह्मा ऋषिः इत्यत्र ब्रह्मा इति एकं पदं, ऋषिः इति अपरं पदम्। अतः ब्रह्मा इत्यत्र विद्यमानः यः तस्य ह्रस्वः भवति इति। कुतः? यतः पदस्य अन्ते तद्वर्तते। तदेव व्याख्यायाम् उक्तं पदान्तग्रहणम् अत्राप्यनुवर्तनीयमेव इत्यर्थः इति। अत्रापि पदान्तग्रहणस्य अनुवर्तनस्य अपेक्षा अस्ति इति। कुतः तत्र उच्यते? नाम पदान्ताः इति कुतः अनुवर्तनीयम्? पदान्ताः इति एतदर्थम् अनुवर्तनीयम् यत् यत्र पदस्य अन्ते कश्चन अक् न भवति, परन्तु पदस्य मध्ये एव भवति, तस्मात् परतः च ऋवर्णः भवति, तत्र प्रकृतिभावः नापेक्षितः, ह्रस्वश्च, अर्थात् ह्रस्वोऽपि नापेक्षितः। न भवतु एतदर्थं पदान्तग्रहणं कर्तव्यम्। तर्हि तादृशं किम् उदाहरणं सम्भवति? यस्मिन् उदाहरणे अक् अपदान्तावस्थायां स्यात्, तस्माच्च अकः परतः ऋ इति वर्णः अपि स्यात् इति, तदर्थं युक्तियुक्तम् अथवा सङ्गतम् उदाहरणम् अग्रे प्रस्तौति। तद् उदाहरणम् इत्थं भवति। आर्च्छत् इति। आर्च्छत् इति उदाहरणम् अस्ति। अस्मिन् उदाहरणे सा स्थितिः लभ्यते। अत्र अक् अपदान्तः भवति, तस्मात् परतः ऋ इति वर्णः अपि भवति। अपदान्तत्वादेव तस्य अकः प्रकृतिभावः ह्रस्वः वा ह्रस्वश्च न भवति।
अर्थात् ह्रस्वसमुच्चितः प्रकृतिभावः न भवति इति। तर्हि कथम् अत्र वयं ज्ञातुं शक्नुमः यत् आर्च्छत् इत्यस्मिन् प्रयोगे अपदान्तः अक अस्ति, ततः परतः ऋ इत्यपि अस्ति। तदर्थम् आर्च्छत् इति प्रयोगस्य क्रियापदम् इदं भवति। इति क्रियापदस्य रूपसिद्धिः अस्माभिः टिप्पणीपुस्तिकायां लेखनीया, श्रुत्वा अवधारणीया, व्याख्यायां च पठनीया। पश्यन्तु, व्याख्यात्रा क्रमशः वदति। ऋगतौ अर्थात् एषः धातुः अत्र अस्ति। लङ्लकारः अर्थात् ऋ इति धातोः लङ्लकारः विधीयते। का स्थितिः? ऋ लङ्, लङः ल अवशिष्यते। ल स्थाने तिबादेशः भवति, तिप्तस्य सिप्तस्थ इत्यादिना सूत्रेण। ऋ ति, मध्ये विकरणप्रत्ययः आगच्छति शप् कर्तरि शप् इत्यनेन। का स्थितिः जाता? ऋ अ ति। तदनन्तरं कथयति पाघ्राध्मा इति ऋच्छादेशः, अर्थात् पाघ्राध्मा स्थाम्नान्तान् दृश्यर्थ इत्यादि सूत्रेण तत्र ऋ इति धातोः स्थाने ऋच्छ इति आदेशः भवति। का स्थितिः? ऋच्छ अ ति। ऋच्छ इति आदेशः छकारान्तः, अतः शपः अकारः तस्मिन् सम्मिलितः भवति। ऋच्छति, ऋच्छति। समीचीनम्। अयं लङ्लकारः, अतः इतश्च इति इकारलोपः, नाम ति इति प्रत्ययः अस्ति खलु, तस्मिन् यः इकारः अस्ति तस्य लोपः भवति। अतः ऋच्छत् इति लभ्यते। अयं धातुः अजादिः, अतः आडजादीनाम् इत्यनेन सूत्रेण अस्य धातोः आडागमः भवति। अट् इति न आट् इति आगमः। सः टित्, टित्वात् यस्य उक्तः तस्य आद्यवयवः भवति, आद्यन्तौ टकितौ इत्यनेन। अतः आ ऋच्छत् इति स्थितिः जायते। समीचीनम्। आ ऋच्छत् इत्यत्र एव अस्माकं करणीयः विचारः अस्ति। तं विचारं पश्चात् कुर्मः। अग्रे रूपसिद्धिं समापयामः। अग्रे कथयति आटश्च इति वृद्धिः। आटश्च इति सूत्रमपि अग्रे पठिष्यते। तेन आ ऋ अनयोः उभयोः गुणः प्राप्तः भवति, परन्तु वृद्धिरेकादेशः भवति। उभयोः स्थाने आ इति वृद्धिः भवति। सा च रपरः सति, नाम उरण् रपरः इति सूत्रबलात् रेफं स्वीकृत्य प्रवर्तते। अतः आर् छत् मेलनेन आर्च्छत् इति रूपं सिद्धं भवति लङ्लकारे। तत्र कथयति, नाम वृद्धेः पूर्वम् आरिच्छति, आरिच्छत् इत्यत्र तत्र कथयति व्याख्याता, आरिच्छत् इति स्थिते आकारस्य, नाम आ इति यः आगमः कृतः खलु, तस्य आकारस्य विषये उच्यते। आकारस्य अकः पदान्तत्वाभावात् नोक्तः प्रकृतिभावः। अर्थात् आरिच्छत् इत्यत्र यः आ इति श्रूयते अक् रूपेण, सः अक् तु अस्ति एव, सः पदस्य अन्ते नास्ति। कथं पदस्य अन्ते नास्ति तत्सर्वं भवन्तः प्रक्रियां दृष्ट्वा ज्ञातवन्तः एव सन्ति। सः तु आगमः अस्ति। ऋच्छ इति धातोः अथवा ऋ इति धातोः आगमत्वेन लब्धः वर्तते। सः आ इति पृथक्तया पदं नास्ति। यथा ब्रह्मा इत्यत्र आ इति
ब्रह्मा इत्यस्य पदस्य अन्त्यः वर्तते, तद्वत् अत्र सा स्थितिः तु नास्ति। अतः पदान्ते अयम् आ इति नास्ति इति कृत्वा ऋत्यकः इत्यनेन यः प्रकृतिभावः उच्यते सः प्रकृतिभावः अत्र न भवति इति। समीचीनम्। अग्रे कथयति। तर्हि पदान्तग्रहणस्य प्रयोजनम् एतावता एतेन प्रत्युदाहरणेन केन आर्च्छत् इति प्रत्युदाहरणेन स्फुटं भवति। समीचीनम्। अग्रे कथयति। न समासे इति पूर्वसूत्रस्थं निषेधवार्तिकम् इह न सम्बध्यते इत्याह अतः कथयति। नाम पूर्वसूत्रे न समासे इति निषेधवार्तिकं खलु पठितं, तस्य अत्र सम्बन्धः नास्ति इति। नाम अयं प्रकृतिभावस्तु तादृशः यत् समासेऽपि प्रवर्तते इति। अतः मूले उक्तं समासे अपि अयं प्रकृतिभावः, नाम अयं प्रकृतिभावः समासे अपि प्रवर्तते इति। समीचीनम्। ततः पश्यन्तु, सप्तानां ऋषीणां समाहारः, तत्र दिक्सङ्ख्ये संज्ञायाम् इत्यनेन समासः भवति। समासविधायकं सूत्रमपि अग्रे कथयन् अस्ति। किं कथयति पश्यन्तु। दिक्सङ्ख्ये संज्ञायाम् इति समासः, तत्र तस्य अर्थः भवति दिग्वाचकाः ये शब्दाः, संख्यावाचकाः च ये शब्दाः, ते शब्दाः समर्थेन सुबन्तेन समस्यन्ते, परन्तु तत्र समस्तपदेन संज्ञा यदि गम्यमाना भवति तर्हि एव, अन्यथा न। सप्तर्षयः इति च परिगणितानां जमदग्निरित्यादीनां सप्तानां ऋषीणां काचित् विशिष्टा संज्ञा वर्तते। नाम तत्र ऋषयः षट् न भवितुम् अर्हन्ति, न च अष्टौ भवितुम् अर्हन्ति, सप्त एव ऋषयः भवन्ति। अतः अत्रापि प्रसिद्धा काचित् संज्ञा वर्तते सप्तर्षयः इति कृत्वा सप्तन् इति संख्यायाः ऋषि इत्यनेन सह समासः दिक्सङ्ख्ये संज्ञायाम् इत्यनेन भवति। तच्च विधानं वयं समासप्रकरणे इतोपि विस्तरेण द्रक्ष्यामः, पठिष्यामः। एवं खलु। तर्हि कथयति अग्रे। सप्तऋषीणाम् इति प्रकृतिभावपक्षे रूपं, नाम समासेऽपि अयं प्रकृतिभावः भवति इति सिद्धान्तितम्। कुतः न समासे इति वार्तिकमत्र न सम्बध्यते इति चेत् व्याख्यानात् प्रयोगवशाच्च लक्ष्यानुसारं समासेऽपि सप्तऋषीणामिति प्रयोगः अपेक्षितः। अतः अग्रे कथयति। तदभावपक्षे तु आदुगुणः इति गुणे रपरत्वे सप्तर्षीणाम् इति भवति। एवं खलु। यस्मिन् पक्षे समासे अयं प्रकृतिभावः न भवति तत्र तु आदुगुणः इति प्रवर्तते एव। अतः सप्तर्षीणाम् इत्यपि पक्षे रूपं भवत्येव इति कश्चन विशेषः तत्र ऋत्यकः इति सूत्रविषयः सूत्रसन्दर्भे अस्माभिः ज्ञातः। एवञ्च ऋत्यकः इति सूत्रस्थः विचारः अपि अत्र भवति सम्पन्नः। अद्यतनपाठाय अत्रैव वयं विरामं यच्छामः।
तत्रैव मङ्गलं भवति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अच्सन्धिप्रकरणस्यास्य प्रकृतिभावसहितस्य 53 पाठः सम्पन्नतां गतः। अग्रिमपाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।